Om Jai Sri Mahagam Ganapatiye Namaha. Om Namo Jai Sri Rama. These slokas from Lord Sri Rama Pattabhishekam are very effective to achieve a job or to solve job or any issues for that matter. This is like a Sanjeevani mantram. Hence, let us try to hear the slokas from Lord Sri Rama Pattabhishekam today from the 71st sloka till 75 slokas and learn them. The text of these slokas are given in the description below. मुक्ताहारं नरेन्द्राय ददौ सक्रप्रचोदितः प्रजगुर्देवगन्धर्वा ननृतुश्चाप्सरो गणाः अभिषेके तदर्हस्य तदा रामस्य धीमतः भूमिसस्यवती चैव फलवन्तश्च पादपाः गन्धवन्ति च पुष्पाणि बभूवुः राघवोत्सवे सहस्रशत अश्वानां धेनूनां च गवां तथा ददौ शतं वृषान् पूर्वं द्विजेभ्यो मनुजर्षभः त्रिसङ्कोटिहिरण्यस्य ब्राह्मणेभ्यो ददौ पुनः नानाभरणवस्त्राणि महार्णानि च राघवः अर्करश्मिप्रतीकासं काञ्चनीं मणिविग्रहाम् ॐ नमो जय श्रीराम